परमात्मने नमः अथ द्वादशोऽध्यायः भक्तियोगः अर्जुन उवाच एवम् सततयुक् श्रीभगवानुवाच मय्यावेश्य मनो नित्ययुक्तापासते श्रद्धया परयोपेता स्ते मे युक्ततमा स्थमचलम् ध्रुवम् सन्नियम्रिय सर्वत्र समबोधयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्यात्पराः अनन्येनैव योगेन मान्ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्या चेतसा शक्नोषि मयि स्थिरम् अभि अथ तदप्यशक्सी कर्म मध्योग्रि सर्वकर्म फलत्यागम तत Said <sweak> you यह यस्मान नो द्विजते नो को नोकानो द्विजते चयह हर्षामर्ष भयोद्वेगै प्रमुक्तो यह सचमे प्रियह अनपेक्षह शुभाशुभ परित्यागी भक्तिमान्यः समे प्रियः समशत्रौ च मित्री च तदापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौने सन्तुष्टो येन केनचित् अनिकेतः स्तिरमते भक्तिमान् मे प्रियो नरः ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः भक्तियोगो नाम द्वादशोऽध्यायः ಚಾನಲ್ನ ಎಲ್ಲ ಹೊಸ ವೀಡಿಯೋಗಳಿಗಾಗಿ ಅನು ಎಜುಕೇಷನಲ್ ಚಾನೆಲ್ನ ಲೈಕ್ ಮಾಡಿ ಶೇರ್ ಮಾಡಿ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹಾಗೆ ಪಕ್ಕದಲ್ಲಿರುವ ಬೆಲ್ ಐಕಾನ್ ಪ್ರೆಸ್ ಮಾಡಿ